श्रीवैकुण्ठविरक्ताय स्वामि पुष्करणे तटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। मङ्गलं चक्रराजाय महनीय गुणात्मने पद्मनाभकरां भोजपरिष्काराय मङ्गलम्। सुन्दराय शुभाङ्गाय मङ्गलाय महोदसे सिंहशैलनिवासाय श्रीनृसिंहाय मङ्गलं। मङ्गलाचार्यपुरोगमैः सर्वैश्च पूर्णैराचार्यैः सत्कृतायास्तु मङ्गलम्। वेदात्मकप्रमाणेन सात्विकैश्च प्रमातृभिः हृदयेन सहस्रैमान् वर्धतां यतिशेखरः। सर्वे जनाः सुखिनो।